secondary, studying in BGS International Residential School. I am going to be presenting a verse, a Sanskrit verse, written by Sri Shankaracharya and composed by Mr. Mahesh Priyadarshini. अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम् अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परं निर्गुणं निर्विशेषं गिरियं परब्रह्मरूपं गणेशं भजेम परं निर्गुणं निर्विशेषं गिरियं परब्रह्मरूपं गणेशं भजेम परब्रह्मरूपं गणेशं भजेम परब्रह्मरूपं गणेशं भजेम गुणातीतमानं चिदानन्दरूपं चिदाभासं सर्वगं ज्ञानमयं गुणातीतमानं चिदानन्दरूपं चिदाभासं सर्वगं ज्ञानमयं मुनिर्षीणाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम परब्रह्मरूपं गणेशं भजेम परब्रह्मरूपं गणेशं भजेम जगत्कारणं कारणज्ञानरूपं सुखानि सुखानि गुणेशं गणेशं जगत्कारणं कारणज्ञानरूपं सुखानि सुखानि गुणेशं गणेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेम परब्रह्मरूपं गणेशं भजेम परब्रह्म